स्तोत्रम् वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेय सा मे श्रियं दिशतु विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दिवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालिलितो रसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गने मातु समस्त जगतां महनीय मूर्तिः भद्राणि मे सतु भार्गवनन्दनायाः बाह्वान्तरे मुरजितश्रितकौस्तु भेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः प्राप्तं पदं प्रदमतः कलियत्प्रभावात् माङ्गल्यभाजिमधुमादिनिमन्मदेन मय्या पतेतदिह मन्दरमीक्षणार्धं मन्दालसं चमकरालय कर्ण्यकायाः दद्या दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसिसो दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयिनी नयनामुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्नवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शर्ङ्गायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि सा साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वीक्षितानि दुरिताहरणोद्यतानि मामेव मातरनिसं कलयं मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्धसम्पदः सन्तनोऽति वचनाङ्गमानसैः त्वां हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोग्ने प्रसीद मह्यम् दिग्गस्थिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषलोकादिनादगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाः बिल्वाटवीमध्य लसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीम् कमलासन पाणिला लक्ष्मीं कमलासनपाणिलाललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्घृणाते धनिकद्वारनिवासदुःखदोग्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरनमोभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारास्तोत्रं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पटेन्नित्यं सकुबेरसमो भवेत् इति श्रीमश्शङ्करभगवत्कृतं कनकधारास्तोत्रं सम्पूर्णम्